श्री आदित्यस्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वानदितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वानदितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः
कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः
सहस्ररश्मिस्तृण भगवान् भक्तिवत्सलः विविश्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तृण भगवान् भक्तिवत्सलः विविश्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तृण भगवान् भक्तिवत्सलः विविश्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे
नमामि शृणुभास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणुभास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वान् दितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणुभास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः
कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वानदितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वानदितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशय राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकन्नमस्कृतः जपाकुसुम संकासो भास्वानदितिनन्दनः ध्वानतेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूर्यस्तौपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिताजयः सहस्ररश्मिस्तरण भगवान् भक्तिवत्सलः विविश्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता दुदुकुष्ठविनाशनः चराचरात्मा मैत्रेयो
मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकरी आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः। श्री आदित्यस्तोत्रम् सम्पूर्णम्।